कामं खलु न मे शक्ता निबद्धस्याभिराक्षसा चित्वा पाशान् समुत्पत्य हन्यामहमिमान् पुनः यदि भर्तृहिताचार्य चरन्तं भर्तृशासनात् पतन्त्येत दुरात्मानो न तु मे निष्कृति कृता सर्वेषामेव पर्याप्तो राक्षसानामहं युधि रामस्य किं तु प्रीत्यर्थं विषक्षिस्ये हमतिरुषम् लङ्काचारयिदत्वया वै पुनरेव भवेतिति रात्रौ न हि सुदृष्टा मे दुर्गकर्मविधानत अवश्यमेव द्रष्टव्या मया लङ्का निशाशये कामं पन्दैश्च मे भूय पुच्छस्योदीप नेन च पीडां कुर्वन्तु राक्षसी न मेऽस्ति मनसः श्रमः तदस्ते स्मृताकारं सत्त्ववन्तं महाकपिं परिग्रह्य सृष्टा राक्षसा कपिकुञ्जरं शङ्खभेरिणि नादैश्च घोषयन्त स्वकर्मभिः राक्षसा क्रूरकर्माणश्च चारयन्ति स्म तां पुरीम् अन्यवीयमानो राक्षो वीर्ययो सुखमरिन्दमः हनुमांश्चारयामास राक्षसानां महापुरीम् अथ पश्यत् विमानानि विचित्राणि महाकपि संवृतान् भूमिभागंश्च सुविभक्तांश्च चक्रवान् वीदिश्च गृहसम्पादा कपिः शृङ्गाडकानि च